संस्कृत शिक्षा विभाग राजस्थान सर्वकार प्रस्तोता अनिल कुमार सोनी प्राध्यापक विद्यार्थिनः भवतां कनिष्ठोपाध्याय कक्षायां स्वागतम् अस्ति। अद्य वयं साहित्यशास्त्रे काव्यशास्त्रलोके प्रथमे भागे रघुवंशं पठिष्यामः। पृष्ठसंख्या अत्र लिखिता अस्ति। भवन्तः जानन्ति यत् भवतां पाठ्यक्रमे काव्यशास्त्रलोके प्रथमे भागे महाकवि कालिदास विरचितं रघुवंशं महाकाव्यस्य प्रथमः सर्गः अस्ति। रघुवंशं महाकाव्यं महाकवि कालिदासस्य रचना अस्ति। अद्य वयं दशमः श्लोकः इति पठिष्यामः। प्रसंगः अस्ति श्लोकेऽस्मिन् महाकविः कालिदासः महाकाव्यस्य समीक्षकाणां विषये स्वीय विचारं प्रकटयति। वस्तुतः महाकविः कालिदासः वदति यत् संत समीक्षकः एव सद् असद् इत्यस्य निर्णयं कर्तुं शक्नुवन्ति। सः वदति श्लोके तं सन्तः श्रोतुमर्हन्ति सद् असद् व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञौ विशुद्धिः शामिकापिव। पुनरेकवारं वदामि। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञौ विशुद्धिः शामिकापिव। पदच्छेदं कृत्वा पठामि। भवन्तः सर्वे अवधानेन श्रूयन्ताम्। अनन्तरम् अनुवाचनं कारयिष्यामि। तं सन्तः श्रोतुम् अर्हन्ति सद् असद् व्यक्तिहेतवः हेम्नः संलक्ष्यते हि अग्नौ विशुद्धिः शामिका अपि वा। सम्प्रति अहं प्रप्रथमं वदामि, अनन्तरं भवन्तः अनुवाचनं करिष्यन्ति। तं सन्तः श्रोतुमर्हन्ति वदन्तु। सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञौ विशुद्धिः शामिकापिव। पुनरेकवारम् अहम् उच्चारणं करोमि। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञौ विशुद्धिः शामिकापिव। अग्रे सरामः। अन्वयः अन्वयः अस्ति अत्र। सद् असद् व्यक्तिहेतवः सन्तः तं श्रोतुम् अर्हन्ति हि हेम्नः विशुद्धिः शामिका अपि वा अग्नौ संलक्ष्यते। पुनरेकवारं वदामि। सद् असद् व्यक्तिहेतवः सन्तः तं श्रोतुम् अर्हन्ति हि हेम्नः विशुद्धिः शामिका अपि वा अग्नौ संलक्ष्यते। अनन्तरं वयं पदार्थः पठामः। अनेन भवन्तः
अस्य अर्थज्ञानं करिष्यन्ति। अत्र हिन्दीभाषायां पदार्थः इति लिखितम् अस्ति। सद् अर्थात गुण, असद् अर्थात अवगुण, व्यक्ति हेतवः अर्थात विचार करने वाले, संतः सज्जन या विद्वान लोग, अर्हन्ति योग्य हैं, ही क्योंकि, ही इति अव्ययपदम् अत्र। हेम्नः स्वर्ण की, विशुद्धि शुद्धता, श्यामिका दोष, अपि वा अथवा, अग्नौ आग में, संलक्ष्यते देखा जाता है। श्यामिका इत्यस्य तात्पर्यं किम? दोष। विशुद्धि इत्यस्य तात्पर्यं किम? शुद्धता। पुनरेकवारं वदामि, सद् अर्थात गुण, असद् अर्थात अवगुण, व्यक्ति हेतवः विचार करने वाले, संतः जानन्ति एव भवन्तः, संतः अर्थात सज्जन या विद्वान लोग, अर्हन्ति योग्य हैं, ही इति अव्ययपदम, ही अर्थात क्योंकि, हेम्नः स्वर्ण की, विशुद्धि ही शुद्धता, श्यामिका अर्थात दोष, अपि वा अर्थात अथवा, अग्नौ आग में, संलक्ष्यते देखा जाता है। अग्रे सरामः। हिंदी अर्थः, हिंदी अर्थः अस्ति, हिंदी अर्थं पठामः। गुण अवगुण का विचार करने वाले सज्जन लोग, गुण अवगुण का विचार करने वाले सज्जन लोग ही रघुवंश नामक महाकाव्य को सुनने योग्य हैं। महाकवि कालिदास कहते हैं कि गुण अवगुण का विचार करने वाले सज्जन लोग ही रघुवंश नामक महाकाव्य को सुनने योग्य हैं, अर्थात सज्जन लोग ही इसको सुनने के पात्र हैं। क्यों? क्योंकि सज्जन व्यक्ति ही तटस्थ रहकर श्रेष्ठ समीक्षा कर सकता है। क्योंकि स्वर्ण की शुद्धि और अशुद्धि तो आग में ही परीक्षित की जा सकती है। सोने को एक स्वर्णकार उसकी शुद्धि अथवा अशुद्धि को आग में ही उसकी परीक्षा करता है। अतः सज्जन लोग किसी काव्य के श्रेष्ठ परीक्षक हो सकते हैं। अतः रघुवंश नामक महाकाव्य सुनने योग्य है किनके द्वारा? सज्जन लोगों के द्वारा। आगे बढ़े। व्याख्या। व्याख्यायां प्रप्रथमं वयं पर्यायपदानि पठामः। पश्यन्तु पर्यायपदेषु सद् अर्थात गुणः, असद् अर्थात अवगुणः, व्यक्ति हेतवः अस्य पर्यायपदार्थः किं? विचारकर्तारः, सन्तः सज्जनः अथवा सज्जन पुरुषः। तम रघुवंश नामक ग्रंथम श्रोतुम श्रवण कर्तुम अर्हन्ति शक्नुवन्ति ही यतो ही हेम्नः स्वर्णस्य विशुद्धि शुद्धता, श्यामिका अशुद्धता, अपि वा अथवा अग्नौ वहनौ एव संलक्ष्यते। अस्य पर्यायपदम् अस्ति ज्ञायते। पर्यायपदानि पठित्वा वयम् अग्रे सरामः। विद्यार्थिनः अवधानेन श्रूयन्ताम्। पुनश्च व्याख्यापदेषु पर्यायपदानां पुनः पुनः अभ्यासं कर्तव्यम्। अग्रे सरामः। भावार्थः। भावार्थे पठामः वयं यथा स्वर्णस्य शुद्धता अशुद्धता च अग्नौ परीक्षते एवमेव काव्यस्य गुण अवगुण विवेककरणाय सज्जनाः विद्वांसः एव समर्थाः सन्ति। पुनरेकवारम् अन्येषु शब्देषु भावार्थं वदामि। यथा
स्वर्णस्य सदोषत्वं निर्दोषत्वं वह्नौ एव ज्ञायते। एवं अत्र काव्ये अपि अर्थात रघुवंश महाकाव्ये अपि गुणदोष विवेककरणाय सज्जन पुरुषाः एव अधिकारिणः इति वदति कालिदासः। हिंदी अर्थे भवन्तः पठितवन्तः एव। अग्रे सरामः छन्दः। अस्मिन् श्लोके अनुष्टुप् छन्दः अस्ति। एतस्य छन्दसः लक्षणं पूर्वश्लोके वर्णितम् अस्ति। प्रथमे श्लोके अहम् अस्य छन्दसः लक्षणम् उक्तवान्। पुनरेकवारं वदामि, भवन्तः अवधानेन श्रूयन्ताम्। श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमं द्विचतुष्पादयोरस्वं सप्तमं दीर्घमन्ययोः। अग्रे सरामः। अलङ्कारः। अस्मिन् पद्ये अर्थान्तरन्यासः अलङ्कारः अस्ति। भवन्तः वरिष्ठोपाध्यायकक्षायां साहित्यशास्त्रे अर्थान्तरन्यास अलङ्कारं पठिष्यन्ति। तस्य लक्षणम् अहं वदामि। भवेदर्थान्तरन्यासो अनुशक्तार्थान्तराभिधा हनुमानाब्धिं मतरद् दुष्करं किं महात्मनाम् इति उदाहरणम्। उदाहरणं किम्? अयं श्लोकः अपि उदाहरणम् अस्ति महाकवि कालिदासस्य। पुनः जयदेवस्य पुस्तके उदाहरणम् अस्ति हनुमान अब्धिं मतरद् दुष्करं किं महात्मनाम्। वदामि अर्थान्तरन्यास अलङ्कारस्य लक्षणम्। अनुशक्तार्थान्तर अभिधा यत्र स्यात् तत्र अर्थान्तरन्यासः भवेत्। यथा उदाहरणम् अत्र श्लोके एव अस्ति। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञौ विशुद्धिशामिकापिव। विद्यार्थिनः यथा कालिदासः उपमा अलङ्कारे सिद्धहस्तः आसीत् तथैव सः अर्थान्तरन्यास अलङ्कारे अपि सिद्धहस्त प्रवीणः च आसीत्। उक्तम् अपि अस्ति अर्थान्तरन्यास विन्यासे कालिदासो विशिष्यते। अग्रे सरामः। विशेषांशः। श्रोतुम्। अत्र श्रु धन तुमन प्रत्ययः। अग्नौ। अग्नौ अग्निशब्दः सप्तमी विभक्तिः एकवचनम्। अग्नौ इत्यत्र अग्निशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अग्रे सरामः। हेम्नः। हेम्नः अत्र षष्ठी विभक्तिः एकवचनं। षष्ठी विभक्तिः एकवचनं। हिनोति हीयते वा हेमन्तस्य हेम्नः। अत्र अमरकोशे वस्तुतः स्वर्णस्य पर्यायवाचिनः सन्ति। वदामि अहं। स्वर्णं, सुवर्णं, कनकं, हिरण्यं, हेमं, हाटकम् इति अमरः। अमरकोशे स्वर्णस्य पर्यायवाचिनः। सत् धन असत् धन व्यक्ति हेतवः। सद असद व्यक्ति हेतवः इति शब्द निर्माणम् अभवत्। इति शब्द निर्माणम् अभवत्। अनन्तरं पुनरेकवारं वयं विचारयामः सद असद व्यक्ति हेतवः। सत् धन असत् धन व्यक्ति हेतवः। सद असद व्यक्ति हेतवः। अत्र सत् गुणः असत् दोषः।
सत च असत च सदसति सदसतो व्यक्ति इति सद असद व्यक्ति सद असद व्यक्ति हेतवः इति सद असद व्यक्ति हेतवः। अवगतं वा? भवन्तः अवगतः खलु? अग्रे सरामः। पुनरेकवारम् अहम् अस्य पद्यस्य उच्चारणं करोमि। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञौ विशुद्धिश्यामिकापिव। अत्र कालिदासः श्रेष्ठसमीक्षकाणां विषये वदति। भवन्तः स्वगृहकार्यं तु कृतवन्तः एव, पुनः अस्य श्लोकस्य व्याख्या स्वपुस्तिकासु कर्तव्या। पुनः अस्य श्लोकस्य संस्कृतभावार्थः अपि भवन्तः जानीयुः। श्लोकस्य कण्ठस्थीकरणम् अपि कर्तव्यम् इति। धन्यवादः। संस्कृत शिक्षा विभागः, राजस्थान सर्वकारः